नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् ऋषभयोगीश्वरचरितमिति 20तम दशकात् समुद्धृतः सप्तमः श्लोकः अहमत्र पठामि। नवाभवन् योगिवरः नवान्ये त्वपालयन् भारतवर्षखण्डान् सैगा त्वशीतिस्तव शेषपुत्राः तपो बलाद्भूसुरभूयमीयुः। अथ श्लोकस्य पदच्छेदः। नव अभवन् योगिवराः नव अन्ये तु अपालयन् भारतवर्षखण्डान् सैगा तु अशीतिः तव शेषपुत्राः तपोबलाद् भूसुरभूयम् ईयुः। अनन्तरं श्लोकस्य अन्वयः। योगिवराः नव अभवन् अन्ये नव भारतवर्षखण्डान् तु अपालयन् सैगा अशीतिः तव शेषपुत्राः तु तपोबलाद् भूसुरभूयम् ईयुः। अन्ते श्लोकस्य सारांशश्च। ऋषभराजस्य शतपुत्रेषु अग्रमः भरतः राजत्वं प्राप। इतरे नवपुत्राः योगिवर्याः अभवन्। अन्ये नवपुत्राः भारतराष्ट्रस्य भूखण्डान् पालयामासुः। शेषाः 81 पुत्राः तपोबलेन ब्राह्मण्यं प्रापदुश्च। धन्यवादः।